मावयं देवानां आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहु माये भयं भगं मित्रमादिन् दस्यम श्रीधम्म अर्यमाणं वरुणगुं सोमम श्रीना सरस्वतीनः सुभगामयस्करत तन्नो मारो मयो भुवा उभे खजन् धनमाता पृथिवी तत्पिता द्योः तत्रावाणः सोमसुतो मयो भुव सदस्विना शृणुतन् धिष्ण्यायुवम् तमीशानं जगतस्तसुखसपतिं धियं जिन्वमभसे भूमहे भयं मा पूखानो जथा वेदसा मसद्भृदि रक्षिता पायुरदधा स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्रार्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः हरिः ॐ मा